अथ श्रीदक्षिणामूर्तिनवरत्नमालास्तोत्रम् मूले वटस्य मुनिपुङ्गवसेव्यमानम् मुद्राविशेषमुकुलीकृतपाणि पद्मम् मन्दस्मितम् मधुरवेषमुदारमाद्यम् तेजस्ततस्तु हृदि मे तरुणेन्दुचूडम् शान्तम् शारदचन्द्रकान्तिधवलम् चन्द्राभिरामाननम् चन्द्रार्कोपमकान्तिकुण्डलधरम् चन्द्रावदातांशुकम् वीणाम् पुस्तकमक्षसूत्रवलयम् व्याख्यानमुद्राम् करैः बिभ्राणम् कलये हृदा मम सदा शास्तारमिष्टार्थम् कर्पूरगात्रमरविन्ददलायदाक्षम् कर्पूरशीतलहृदम् करुणाविलासम् चन्द्रार्धशेखरमनन्तगुणाभिरामम् इन्द्रादिसेव्यपदपङ्कजमीशमीरे द्युद्रोरथस्वर्णमयासनस्थम् मुद्रोल्लसत्कायमुदारकायम् सद्रोगिणीनाथकलावतंसम् भद्रोदतिम् कञ्चन चिन्तयामः उद्यद्भास्करसन्निभम् त्रिनयनम् श्वेताङ्गरागप्रभम् बालम् मौञ्चिधरम् प्रसन्नवदनम् न्यक्रोधमूले स्थितम् पिङ्गाक्षम् मृगशावकस्थितिकरम् सुब्रह्मसूत्राकृतिम् भक्तानाभयप्रदम् भयहरम् श्रीदक्षिणामूर्तिकम् श्रीकान्तद्रुहिणोपमन्युतपनस्कन्देन्द्रनन्द्यादयः प्राचीना गुरवोऽपि यस्य करुणा लेशाद्गदा गौरवम् तम् सर्वादिगुरुम् मनोज्ञवपुषम् मन्दस्मितालङ्कृतम् चिन्मुद्राकृतिमुक्तपाणिनलिनम् चित्ते शिवम् कुर्महे कपर्दिलम् चन्द्रकलावतंसम् त्रिनेत्रमिन्दुम् प्रतिमक्षताज्वलम् चतुर्भुजम् ज्ञानतमक्षसूत्र पुस्ताग्निहस्तम् हृदि भावयेच्छिवम् वामोरूपरि संस्थिताम् गिरिसुताम् अन्योन्यमालिङ्गिताम् श्यामामुत्पलधारिणीम् शशिनिभाम् चालोगयन्तम् शिवम् आश्लिष्टेन करेण पुस्तकमतो कुम्भम् सुधापूरितम् मुद्राम् ज्ञानमयीम् दधानमपरैः मुद्राक्षमालम् भजे वटतरुनिकटनिवासम् पटुतरविज्ञानमुद्रितकराब्जम् कञ्चन देशिकमाद्यम् कैवल्यानन्दकन्दलम् वन्दे